देवायुचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतः स्मतं रुद्रायै नमो नित्यायै गरिजै धात्र्यै नमो नमः यस्नावै चन्दुरूपिण्यै सुखावै सततं नमः कल्याणै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः दुर्गा वै दुर्गपारा वै सारा वै सर्वकारिण्यै ख्यात्यै तथैव कृष्णा वै धूम्रा वै सततं नमः अतिशौमातिरुद्रा वै नतास्तस्मै नमो नमः नमो जगत्प्रतिष्ठा वै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सविदिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्या विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्रियाणामधिष्ठात्री
भूतानां चाखिलेषु या भूतेषु सततं तस्मै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णं मे तद्व्याप्या जगत् नमस्तस्मै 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 नमो नमः स्तुतासुरहि पूर्वभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु शाना शुभेतुरीश्वरी शुभानि भद्रान्न विहन्तु चापदः या सम्प्रतं चुद्धतद्वैत्यतपितै रस्माभिरीशा च सुरै नमस्यते या च स्मिता तत्क्षणमेव हन्ति नः सर्वापदभक्तिविनम्रमूर्तिभिः।